अङ्गुष्ठे स्क्रीनु तीडनम् नोटिफिकेशन् विहारार्थे प्रभाते मोबैल् दर्शनम् मोबैल् मे वसते 4G सर्वतम् नेट्वर्कम् मण्डले द्वितीयपत्नी नमस्तुभ्यम् प्रथमपत्नी क्षमस्व मे जियो नेट्वर्क् त्रिपुरान्तकारी एर्टेल् ऐडिया सर्वम् परारि नेट् उचितम् हुच्चु खचितम् मोबैलस्य कृतम् तथम् कुलदेवता वाट्सप् फेस्बुक्कौ इष्टदेवता इण्टर्नेट् वा त्वो परमात्मः मोबैलो स्वर्गमीदृशम् फेस्बुक्के कृतम् कर्म वाट्सप् मे पुनराकृत घळिघळिगे दर्शनम् कुर्यात् मनःसन्तोषमम् भूयात् मोबैल् यूजर् नित्यमौनी प्रतिक्षणम् ब्रौसिङ्ग् कर्मणि अप्डेट् चेक्किङ्ग् चापल्यस्य सायम् प्रातः मोबैल् तीडम् इण्टर्नेट्टस्य धर्मस्य ब्रौसिङ्गे नित्यपूजनम् नेट्टुम् नश्यति मतिभ्रंशात् पृष्ठज्वलितमार्जालः स्मार्ट् फोनाय विद्महे 4G सिंहाय धीमहे तन्नो नेट्वर्क् प्रचोदयात् इति श्रीमद्मोबैल् गीतासु उपनिषत् कलियुगतविद्यायाम् मोबैल् शास्त्रे श्री टेक्नालजी पुराणे डिवैस् काण्डे सूर्यसारथिरचितम्।